ओम आम अंगारकाय नमः भौमाय नमः भौमो बरामरे नमः उद्वदिशाग्नेः वदिताकीर्ते ओम भूम बुधाय नमः बुधभद्रिकाय नमः नमः ओम बृहस्पति आदि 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 जल चढाइनु। ओम नमः सम्भवाय नमः भवाय नमः शङ्कराय मस्कराय नमः शिवाय शिवद्राय साम सदा शिवाय नमः त्यही चढाइनु। ओम शिव नाम शिष्य पिता नमस्ते अस्तु मामाय गुंसे हे नमः दयामे खन दाय बदन नाय राय शिवजाय शिवजाय। यसमा जौ तिल त छैन होला, यो बेलुका। ओम वनस्पति रस भूतो गणाधिगणोतम अग्रे या सर्वदेवानां धूपो यं प्रतिगिरताम इदा गंगा वेहे वदनमे अक्षुतस्य वीरगुं सर्वगणगुं स्वस्तये आत्मशनिवद शनिवस शनिभोग शनिवसनि अग्निः पदां बहुलान्यकृतं परितोऽस्मसुदत्तं कर्पूर गौरं करुणावतारं संसारसारं मधुकेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। त्वमेव माता पिता त्वमेव ओम ब्रीं बृहस्पति नमः बृहस्पति धनिकाय नमः अमः अनपरिशुद्धरसं ब्राह्मणव्यवयसर्मया नमः नमः सन्नदेवीरवष्टायापो वन्तु विदय सन्तु रविसर्वन्तु न ओम सं शनिश्चराय नमः शनिश्चराभ्यां नमः केतवे नमः केतु विकटाभ्यां नमो नमः ब्रह्म मुरारी त्रिमूलान्तकारी भानुशशि भूमि ब्रह्म मुरारी त्रिमूलान्तकारी भानुशशि भूमि सुगौरस्य पुरुष सुग्रह शनि राहुकेतवः सर्वे ग्रहाः निगरा भवन्तु सूर्य सौर।